अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। न्यायभाष्ये प्रथमाध्यायस्य प्रथमाङ्के द्वितीयं सूत्रं तस्य द्वितीयोऽयम् अनुवर्तनो वर्गः अनुवर्तनरूपो वर्गः। दुःखजन्मप्रवृत्तिदोषमिथ्याज्ञानानामुत्तरोत्तरापाये तदनन्तरापायात् अपवर्गः इति सूत्रस्य व्याख्यानं। तत्र तत्त्वज्ञानात् मिथ्याज्ञानम् अपैति इत्युक्तम्। षोडशपदार्थानां तत्त्वज्ञानात् किं मिथ्याज्ञानमिति चेत् मिथ्याज्ञानमित्याकारकं कीदृशं भवति? भ्रमात्मकं ज्ञानमपि भवति, विपर्ययरूपं ज्ञानमपि भवति, अप्रतिपन्नं ज्ञानमपि भवति, सर्वं तदपि दर्शयति अत्र। सभये निर्भयमिति ज्ञानं, जुगुप्सिते अभिमतमिति ज्ञानम्, एतत् सर्वं मिथ्याज्ञानं। तत् तत्त्वज्ञानात् गच्छति। पदार्थानां तत्त्वम् एतादृशम् इत्यवगच्छति चेत् एतादृशमिथ्याज्ञानादिकं न भवति। प्रेत्यभावः इत्याकारक पुनर्जन्म इत्याकारकविषयेपि मिथ्याज्ञानं वर्तते। पुनर्जन्म नाङ्गीकुर्वन्त्येव, पुनर्जन्म इत्येवं रूपेण नास्ति, प्रेत्य भवति इति कथं? गतवान् चेत् गतवान्। प्रेत्य भवति इति चेत् पूर्वजन्म उत्तरजन्मनः निमित्तं भवति, तन्नास्ति एव। जन्म इत्याकारकम् अनिमित्तं, जन्मनः उपरमोऽपि न भवति। जन्म उपरमः भवति चेदेव खलु मोक्षः, जन्मोपरम एव मोक्षः। पुनर्जन्म नास्ति इति चेत् कोऽर्थः? दुःखं नास्ति इत्यर्थः। दुःखं नास्ति इति चेत् कोऽर्थः? मोक्षः। किं दुःखं नास्ति? आत्यन्तिकदुःखं, पुनः अपरं किमपि दुःखमेव नोद्भवति, तत्तादृशं तत्तादृशः दुःखनाशः। अतः प्रेत्यभावः एव नाङ्गीक्रियते। किमपि निमित्तेन सः जन्म प्राप्नोति इत्येव नास्ति, जन्म उपरमः इत्याकारकः अपि अनिमित्तः एव, सः अनन्तः। अनन्तश्चेति नैमित्तिकस्सन् अकर्मनिमित्तः प्रेत्यभावः। किमपि निमित्तेन भवति परन्तु कर्म इत्याकारकं निमित्तं नास्ति, स्वभाव एव निमित्तम् इति किमपि भवेत्। अतः किमपि कारणेन जन्म भवति चेत् तत् कारणेनैव पुनः जन्म उपरमः इत्यादयो भवति। अतः स्पष्टयन्ति, देहेन्द्रिय बुद्धि वेदना सन्तान उच्छेद प्रतिसन्धानाभ्यां निरात्मकः प्रेत्यभावः। प्रेत्यभावः इत्याकारकः तत्र वस्तु इत्याकार तादृशः वस्तुविशेषः एव नास्ति इति विद्यमानमिथ्याज्ञानं यत् इत्याकारकं यत् मिथ्याज्ञानमस्ति तत् तत्त्वज्ञानात् अपगच्छति। प्रेत्यभावविषयकतत्त्वज्ञानात् प्रेत्यभावः इत्याकारकः पदार्थविशेषः वर्तते, सः एषः जीवः प्रकर्षेण एति एतस्मात् शरीरात् गत्वा स्वकीयपूर्वकर्मनिमित्तानुगुणं पुनः जन्म प्राप्नोति। कं यं कमपि योनिं प्राप्नोति
कर्मानुगुणम्। कर्म शुभं चेत शुभाम योनिम अश्नुते, अशुभं चेत अशुभम योनिम प्राप्नोति, श्वयोनिम सूकर योनिम वा चांडाल योनिम वा प्राप्नोति, शुभं चेत ब्राह्मण योनिम वा क्षत्रिय योनिम वा वैश्य योनिम वा प्राप्नोति। येन येषः स्वकीय कर्मादिना अनुष्ठानादिना नित्य नैमित्तिक प्रायश्चित्तादि कर्म समुदयेन अभिवृद्धो भवेत्, उद्धृतो भवेत्, सदवकाशं प्राप्य उत्तीर्णः भवेत्, तत्तादृशं जन्म प्राप्नोति, शुभं कर्म वर्तते चेत्। अतः कर्म इत्याकारकं निमित्तं तन्निमित्तानुगुणं तत्कृते प्रेत्यभावो भवति इत्याकारक तत्त्वज्ञानेन एतादृशं मिथ्याज्ञानम् अपगच्छति। प्रेत्यभाव अनन्तरं अपवर्गे भीष्मः कल्वयं सर्वकार्यो परमः। अपवर्गः इति एकं तत्त्वमस्ति, अपवर्गविषये तु कियत् कार्यं कर्तव्यं, तदानीमेव खलु मोक्षं प्राप्नोति। तदर्थं पूर्णरूपेण जाग्रतो भूत्वा जन्मसमयादारभ्य स्वशरीरवियोगपर्यन्तं शास्त्रेषु विहितक्रमेणैव निखिलं कर्म, बृहत् कर्म तु भीष्मः कर्मसमुदयः, नित्यकर्माणि एव कियन्ति वर्तन्ते। तन्मध्ये वयम् इदानीं केवलम् एकं सन्ध्यावन्दनं कुर्मः, कदाचित् कदाचित् न कुर्मः। प्रतिनित्यं यत् कर्तव्यं देवऋषि पितृतर्पणं तन्न कुर्मः, प्रतिनित्यं यत् कर्तव्यं वैश्वदेवं तन्न कुर्मः, प्रतिनित्यं यत् कर्तव्यम् अग्निहोत्रं तन्न कुर्मः। एतत् सर्वकर्मादिकं भवति चेत् दिनपूर्णं तत्रैव गच्छति, तत्रैव गच्छति इति कृत्वा भीत्या तत्र प्रविशामः एव न, परन्तु तदेव मम दायित्वम् इति अहमपि न स्पष्टरूपेण साक्षात्कृत्य अवगन्तुं सिद्धः अस्मि, अतः न करोमि। अतः एषः भीष्मः सर्वकार्यं, अतः सर्वकार्योपरमकार्यमस्ति खलु, अपवर्गः कः? सर्वकार्य उपरमः, तत्तु भवितुमेव नार्हति। सर्वकार्योपरमरूप अपवर्गः इति चेत् तद्भवति वा? चेत् एतत् करोतु इति चेत् तं न करोति नित्यकार्यं, तत् अत्यन्तं बृहत् इति कृत्वा तस्मात् च्युतो भवति। किमपि मा करोतु एवं रूपेण विद्यमान अवस्थां प्राप्तुमेव अपवर्गम् इत्येव वदामः चेत् ये कस्य हो सकता है? कुछ भी नहीं करो, सर्व सुख दुख ध्वंसः मोक्षः, तादृश सर्वकार्योपरम रूप अवस्थायां भवितुम् अर्हति वा? न। एवञ्च सर्व विप्रयोगः, सबको छोड़ना है, कौन तैयार है? कोई तैयार नहीं होते। बहुभद्रकम लुप्यते, सभी छोड़ देंगे तो हमें तो जो मिलना है वो भी छुप जाएगा। इति कृत्वा सर्व कार्य उपरम रूप अति भीष्म अपवर्गे कोपि प्रवृत्तयेव न भवति। किं वदति तदपि, कथं बुद्धिमान कश्चित् एतादृश सर्व सुख उच्छेद रूपं चैतन्यं अपवर्गं रोचयेत्, अमुम अपवर्गं रोचयेत्? सुखमपि दुःखरूपेण मत्वा तत् परित्यक्तव्यं खलु, विच्छेद उच्छेदः भवेत्। सः इच्छेत्, कोऽपि न इच्छेत्,
एतादृशरूपेण विद्यमानमिथ्याज्ञानादिकं तत्तद्वस्तुनः तत्त्वस्य ज्ञानप्राप्त्या निर्गच्छति। तदानीं तत्त्वज्ञानात् मिथ्याज्ञाननाशः, मिथ्याज्ञाननाशे सति यत् दोषाः अपगच्छन्ति, दोषाः आगच्छन्ति चेत् प्रवृत्तिः इति प्रवृत्तिः इति चेत् पुण्यपापं, पुण्यपापं न भवति, पुण्यपापमेव नास्ति इति चेत् तदानीं जन्म नास्ति। पुण्यानुगुणं पापानुगुणमेव खलु जन्म, जन्मैव नास्ति इति चेत् तदानीं दुःखमेव नास्ति। दुःखापाये दुःखं नास्ति इति चेत् मोक्षः, मोक्षः निश्चयः। अतः तत्त्वज्ञानेन मिथ्याज्ञानस्य नाशः भवति इति चेत् मिथ्याज्ञानं तत्त्वज्ञानस्य एकं विरुद्धं तत्त्वम्। मिथ्याज्ञानविपर्यये विपर्ययरूपेण तत्त्वज्ञानं व्याख्यातम्। कथं तु व्याख्यातम् इति चेत् तत्त्वज्ञानात् मिथ्याज्ञानस्य नाशो भवति, अतः तत् मिथ्याज्ञानं मिथ्याकारकं तत्त्वज्ञानस्य कृते विपर्ययरूपं तत्त्वं, विरुद्धं तत्त्वं, विरुद्धं तत्त्वम्। अतः तद्विरुद्धं तत्त्वम् एतदागच्छति चेत् निर्गच्छति। तत्त्वज्ञानं कीदृशम् इति चेत् अनात्मनि आत्मेति, आत्मनि अनात्मेति ज्ञानं मिथ्याज्ञानम्, आत्मनि आत्मेति अनात्मनि अनात्मेति ज्ञानं तत्त्वज्ञानम्। इदमात्मा अयमात्मा, आत्मनि आत्मेति ज्ञानम्, इदं शरीरम् इदम् अनात्मा अस्मिन् अनात्मेति ज्ञानं तत्त्वज्ञानम्। यावत्पर्यन्तम् एतस्मिन् संसारे केवलं शरीरसुखे एव भवामः तावत्पर्यन्तं वयम् इदमेव शरीरमेव आत्मा इत्येव विभाव्य गच्छामः। यदा च आत्मा इत्याकारकः शरीरात् सर्वथा अतिरिक्तः, इन्द्रियेभ्यः भिन्नः, ज्ञानात् भिन्नः, बुद्धिः तस्मात् भिन्नः, मनः अन्तरिन्द्रियं तस्मात् भिन्नः, प्राणः यो मुख्यप्राणः तस्मादपि अयं जीवः भिन्नः इत्याकारकं ज्ञानं भवति तत् तत्त्वज्ञानम्। आत्मनि आत्मज्ञानम् ूपेण पश्यति, मनोरूपमन्द्रियं तरणरूपेण उपादाय मनुष्ये, मनः मनः आत्मनः एकं करणम् अन्तःकरणं साधनम् इति ज्ञानं प्राप्नोति। तेन एतावत्पर्यन्तं यत् मनसि आत्मबुद्धिः आसीत् तदपगच्छति, प्राणे आत्मबुद्धिः आसीत् तदपगच्छति, शरीरे अत्यन्तं नीचरूपेण आत्मबुद्धिः आसीत् तदपगच्छति। अतः वदति मिथ्याज्ञानस्य विपर्ययरूपेण विद्यमानं तत्त्वज्ञानं कीदृशं भवति इति चेत् आत्मनि तावत् अस्ति आत्मा इति, अनात्मनि अनात्मा इति, आत्मा इत्याकारकः कश्चन वर्तते एष एव इति। चार्वाकप्रभृतयः तु आत्मा इति नाङ्गीकुर्वन्ति एव, शरीरमेव आत्मा इति वदन्ति। आत्मा इति कश्चन अतिरिक्तः वर्तते इति ज्ञानं भवति चेत् तत्त्वज्ञानं, मिथ्याज्ञानस्य विपर्ययरूपज्ञानम्। एवं दुःखे अनित्ये अत्राणे सभये जुगुप्सिते हातव्ये च यथा विषयं दुःखे दुःखमिति ज्ञानम्, अनित्ये अनित्यत्वज्ञानम्, अत्राणे अत्राणत्वज्ञानं, सभये सभयत्वज्ञानम्,
जुगुप्सिते जुगुप्सितमिति ज्ञानम् हातव्य इदं हातव्यं त्यक्तव्यं अयं संसारः त्याज्यः। कुछ भी लेके नहीं जा सकते है, धनकनकादिकं अत्रैव त्यक्तव्यं नाशयितव्यम्। एतादृशं यत् ज्ञानं भवति तद्ज्ञानं तत्त्वज्ञानं, तद् मिथ्याज्ञानस्य विपर्ययरूपम् इदं यथा विषयं तत्तद्विषयानुगुणत्वेन रूपेण तत्र इदं प्रामाणिकरूपेण तत्त्वज्ञानम् इत्येवं रूपेण वेत्तव्यं ज्ञातव्यम्। प्रवृत्तिः भवति चेत् तत्र निमित्तरूपेण कर्म वर्तते इति तत्त्वज्ञानं, कर्म नास्ति इत्येतत् मिथ्याज्ञानम्। अपने को मनमानी करना है इसलिए कर्म स्वीकारेंगे, मनमानी नहीं करना है, कुछ सहारा पकड़ना है, तदेव कर्म। मनमानी करेंगे तो कहां अंत होगा ही नहीं ना। अतः स्पष्ट है कि प्रवृत्तौ किम कारणम अस्ति निमित्तम्, निमित्तं कारणं, कारणं तु कर्म अस्ति कर्म इति, यत् कर्म वर्तते तत् कृते फलं वर्तते इति। यत् कर्म इदानीं कृतं तत् कृते फलमस्ति इति ज्ञातव्यं, तदानीमेव अस्मिन् जन्मनि उत्तमं कर्म कुर्मः, कर्म कुर्मः। जो किया उसका फल कुछ है ही नहीं ऐसा बोलेंगे तो सभी कुछ भी करेंगे, सभी क्या हम ही ऐसा हो जाएंगे। यत करोति उसको तो आपको भुगतना पड़ेगा, ये जागृत बुद्धि हमारा मन में है तो हम करते वक्त सोचते हैं क्या करूं या ना करूं, ये उत्तम है या अनुत्तम है, ये करने से मुझे फल भुगतना नहीं पड़ेगा तो करूं। अस्ति कर्म फलम इत्याकारकम् दोष निमित्त संसार कश्चन जीवः अतिरिक्तः अङ्गीकृतः चेदेव प्रेत्य भवति इति, क्योंकि प्रेत्य शरीरं गच्छति गतं, तदनन्तरं अहं जीवं अतिरिक्तं अङ्गीकरोमि चेदेव पुनर्जन्म इत्यायाति। अतः प्रेत्य भावे अस्ति कहा जीवः जन्तु विशेषः कस्मात् अतिरिक्तः एतस्मात् पांचभौतिकात् देहात् मनसः अपेक्षया बुद्ध्यपेक्षया प्राणानाम् अपेक्षया अपि अतिरिक्तः कश्चन जीवः अस्ति इति अंगीकरोति चेदेव कर्म कर्मफलं प्रेत्य भावः इति संगच्छति, अन्यथा प्रेत्य भवति इत्येव न भवति। आत्मा वा सत्त्वः वर्तते विद्यमानः आत्मा इति, यः प्रेत्य भवेति कः भवति प्रेत्य आत्मा, आत्मा नित्यः अस्ति चेदेव खलु गत्वा आयाति। यदि नित्यः कश्चन नाङ्गीकृतः तर्हि प्रेत्यभावः वक्तुमपि अशक्यः। निमित्तवत् जन्म, जन्म यदस्ति तत् कृते किमपि निमित्तमस्ति एवमेव न भवति, अकस्मात् जन्म न भवति, कोई भी कहां भी कैसे भी जन्म ले जाएगा आ जाएगा ऐसा तो है ही नहीं। यहा यत्र यदा
यस्मिन् जन्म प्राप्नोति तत्कृते तत्पृष्ठभूमौ किमपि जन्म निमित्तं कारणभूतं अस्त्येव तदेव कर्म। मैं मेरा कर्म के अनुसार ऐसा एक जगह में, ऐसा एक स्थान में, ऐसा एक दंपति में, ऐसा एक संतान के रूप में आया भगवान तद्वत् एक ही को भी जीव है वो मेरा। अचेतन में भी एक जीव है अंदर, अप्रतिबुद्धा पाषाणवत वर्तते तत्कृते कदा सदवकाशो भवति चेतनवत् न जानीमः, विवेकी कदा भवति न जानीमः। केचन सस्येषु जीवाः वर्तन्ते, ते जीवाः जीवन्ति, प्रफुल्लितानि भवन्ति, विकसन्ति, जीर्णानि भवन्ति, परन्तु विवेको नास्ति। विवेकरू विशिष्टं जन्म कदा आयाति न जानीमः। तथा कर्म निमित्तमस्ति तदीय कर्मानुगुणं इतोपि पंच वा षड् जन्म अनन्तरं भवेत्, इतोपि शताधिक जन्म अनन्तरं अपि भवेत्, को जानाति। अतः तत्र निमित्तं तु किमपि अस्ति एव, निमित्तवत् जन्म, निमित्तवान् जन्मोपरमः, जन्म उपरमः अपि निमित्तकारणात् निमित्ताधारणेव भवति। यावत् पर्यन्तं दुःखं पूर्णं न भवति तावत् पर्यन्तं जन्म उपरमः एव न भवति, जन्मोपरमः भवति चेदेव मोक्ष। अगले जन्म नहीं होगा ऐसा निर्णय हो जाना, इसलिए इतना सभी मैं वैष्णव बन जाऊंगा, मैं ये बन जाऊंगा, अभी ही शरणागत हो जाऊंगा, प्रपत्न हो जाऊंगा, अगला जन्म होगा ही नहीं। हाँ तत्कृत अभी केवल की निमित्त वस्तु कारण वस्तु, आपने मनमानी कर दिया तो मुझे जन्मोपरम है, मोक्ष ही है, मैं वैष्णव हो गया, ऐसा आप सोचेंगे तो हो जाएगा क्या? ना होगा। किमर्थम जन्मोपरम से कृते अभी निमित्तम वर्तते इत्या इति जन्मोपरमः अनादि जीवः अनाद्य विद्या संचित कर्म क्रमेण खलु जरामरण संकुले प्रवृत्तो भवति। अतः एवं रूपेण अनादि चेत् प्रवाह अनादि प्रेत्यभावो अपवर्गान्तः इति नैमित्तिकः सन् प्रेत्यभावः प्रवृत्तिनिमित्त इति नैमित्तिकः सन् प्रेत्य प्रेत्यभावः अपि नैमित्तिकः निमित्तकारणस्य आधारेण भवति, निमित्तम् आधारीकृत्यैव भवति, जन्मोपरमः अपि निमित्तम् आधारीकृत्य भवति। अतः आत्मकसन देहेन्द्रिय बुद्धि वेदना संतान उच्छेद उच्छेद प्रतिसंधानाभ्याम प्रवर्तते यशा जीवः प्रवृत्तो भवति पुण्ये पापे च प्रवृत्तो भवति। केन देहेन्द्रिय मन बुद्धि वेदना संचेद संतान उच्छेद प्रतिसंधानाभ्याम एतत् सर्वोपि नष्टोपि भवति पुनः आयाति। यदा नूतन जन्म प्राप्नोति तदानीम् इमान्येव इन्द्रियाणि पुनः तत्र आयाति, देहः आयाति, अपरः आयाति, जन्मानुगुणत्वेन रूपेण आयाति। अपवर्गे शान्तः कल्मयं सर्वविप्रयोगः सर्वोपरमोपवर्गः यदा च अपवर्गः प्राप्तो भवति तदानीं शान्तः। जन्म उपरमः अभूत् दुःखं नास्ति, दुःखनाशात् मोक्षः निश्चयसम् निश्चयसमेव अपवर्गः अपवर्गः प्राप्तः इति चेत् सर्वविप्रयोगः किसी के साथ सम्बन्धः
सर्वविप्रयोगरूपः अयम् अपवर्गः बहुच कृच्छ्रम घोरं पापं पापकं लुप्यते इति कथं बुद्धिमान् कथं बुद्धिमान् सर्वदुःखोच्छेदं सर्वदुःख असंविदम् असंविदम् अपवर्गं नरोचयेदिति भवान् वदति बहुभद्रकं लुप्यते इति कथम् अपवर्गं रोचयेत् इति उक्तम् कथम् अपवर्गं न रोचयेत् इति चिन्तनीयम् तत् तत्त्वज्ञानम् अपवर्गविषयकं तत्त्वज्ञानम् कोई नास्तिक आके ये नहीं है ऐसा बोल दिए तो उसको स्वीकार करते हुए यही तत्व है ऐसा हमें नहीं समझना है ये तत्व नहीं है ये तत्व है अतः अपवर्गः इत्याकारकः वर्तते सच अपवर्गः सर्व दुःख उच्छेद रूपः सर्व दुःख उच्छेद रूपं तत् सर्व दुःख असंविदम् दुःखस्य ईषदपि संपर्कः न भवति तत्तादृशम् अपवर्गं कथं बुद्धिमान् न रोचयेत् इति अपवर्गविषयकं तत्त्वज्ञानं तत् तेन अपवर्गविषयकं तत् यत् पूर्वं मिथ्याज्ञानम् आसीत् तत् अपगच्छति तद्यथा मधुविषसंवृत्तान्नम् अनादेयमिति एवं सुखं दुःखानुषक्तम् अनादेयम् सत्सत्यं भोः परन्तु तत्र सुखमपि दुःखं भवति खलु सुखमपि दुःखं परन्तु दुःखमिति जानाति चेत् तत् त्यजति कथम् इति चेत् मधु मधु एव मधु यदि विषसंपृक्त अन्नेन सह आयाति तर्हि तद् मधु त्याज्यं कदाचित् दुःखम् अन्तौ भवति कदाचित् दुःखं मध्ये भवति कदाचित् दुःखम् अन्ते भवति दुःखं मध्ये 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 वारं वारं भवति इसलिए बोलते हैं संतो कि ये छोटा सा दुख के लिए क्यों इतना बड़ा पहले से अंत तक दुख में ही के संसार का दुख लेना है संत बन जाओ सुखम इत्याकारकम् दुःखेन सम्यक् मिश्रम् मिश्रितं वर्तते दुःख असंपुटितं सुखं जगति तले संसारे नास्त्येव ततो गत्वा अतः कीदृशं सुखमापाप्तव्यं सर्व सुख दुःखादि उच्छेद रूपं तत्तादृशं सर्वोपरम रूपं सुखमेव अस्माभिः आदर्तव्यम् तदेव एकविंशति दुःखध्वंसरूपः अपवर्गः स च अपवर्गः दुःखाभावे एव भवति अतः दुःखोच्छेदे अपवर्गः उत्तरोत्तरापायादनन्तरतदनन्तरापायादपवर्गः तत्त्वज्ञानाशान् मिथ्याज्ञाननाशः मिथ्याज्ञाननाशात् प्रवृत्तिनाशः प्रवृत्तिनाशात् जन्मनाशः जन्मनाशात् दुःखनाशः दुःखनाशात् अपवर्गः अपवर्गः दुःखनाश एव अपवर्गः दुःखनाशात् अपवर्गः इति इदं द्वितीयसूत्रम् अनुसृत्य यत् भाष्यं महर्षिणा गौतमेन अनुगृहीतं तदापाततः स्थूलदृष्ट्या सरलरूपेण किञ्चित् अस्मत्कृते यथा बोधो भवेत् तथा यदि इतोपि किञ्चित् अधिक
अवधानम् अपेक्षितं तर्हि अग्रेपि वयं चिन्तयितुं शक्नुमः. अतस्तात् भाष्यानुगुणव्याख्यानमपि वर्तते, तत्सर्वमालोकयामः चेत् इतोपि प्रतिशायितज्ञानादिकं विषयादिकम् अस्मत्कृते समुपलभ्यते. तत्त्वज्ञानात् दुःखजन्म प्रवृत्तिदोषमिथ्याज्ञानानां तरोत्तरापाये तदनन्तरापायालपवर्गः. ॐ तत्सत्.